अरे भवन्तः सर्वप्रथमवर्षस्य छात्रा सन्ति किम्? अत्र वरिष्ठान् तिष्ठान् सन्ति तर्हि भवन्तः सर्वे एतत् द्रष्टुं न शक्नुवन्ति वा? पश्यन्तु तेषाम् अनुशासनं नास्ति। क्षमस्व भ्राता। भ्राता, किं भवन्तः वा अत्र पारिवारिकसम्बन्धस्थापनार्थम् अत्र आगतवन्तः वा? अत्र आगच्छतु। की भवन्तः व्यावसायिकपाठ्यक्रमस्य नीतिशास्त्रं न जानाति? महोदय महोदया वदन्तु। सुप्रभात शुभमध्याह्न शुभरात्रि इति शुभकामना करोतु। क्षमस्व महोदया। क्षम्यतां, किमपि नास्ति, गत्वा अस्मान् अल्पाहारम् आनयन्तु। महोदय धनं। वरिष्ठानां धनं याचनं। कुक्कुट भवतु। किमर्थं त्वं स्थिरमसि? आगच्छतु, इदानीं गायन्तु। मम नयने मृगनयने ते प्रेमनिमग्ने, तव नयने मृगनयने मे प्रेमनिरूढे, यो दर्शनीयस्मरसिंह तमेव, यो दर्शनीयस्मं विस्मरसिंह कथं, ते रूपमतिदिव्यं श्रीवल्लीनेनद्वये मे स्थिरं, हो ते रूपमतिमधुरं श्रीवल्ली। महोदय, अस्माभिः व्याख्यानार्थं विलम्बः जातः, कृपया वयं गच्छामः वा? यावत् भवतः दण्डः न सेव्यते तावत् कोऽपि कुत्रापि न गमिष्यन्तु। की एतादृशान् वस्त्रान् धारयसि? आधुनिकवेशभूषा अस्ति वा? किं भवन्तः केशान् विमुच्य फेशन् प्रदर्शने अत्र आगता वा? एताः अस्माकम् अभ्यासपत्रिकाः सन्ति। तथा इदं 2 दिनात्पर्यन्तं पूर्णं करणीयम् अस्ति। परन्तु महोदय, अस्माकं श्वः परीक्षा अस्ति। तस्य विषये वयं किमपि न जानीमः। यदि 2 दिनपर्यन्तं न सम्पन्नं भवती तिर्य ध्यानं कुर्वन्तु। इदं बहुलं भवति। अस्माभिः अस्मिन् विषये किमपि करणीयमस्ति। एतत् सर्वम् अस्माकं कक्षायाः अध्यापकाय कथयामि। अहं प्रविशामि वा? आगच्छन्तु सर्वे। अस्मिन् विषये भवतः किमपि समस्या अस्ति वा? आं महोदय, केचन वरिष्ठाः अस्मान् बहुकालात् अकारणम् उत्पीडयन्ति। वयं भवन्तं वक्तुं प्रयत्नं कृतवन्तः, किन्तु वरिष्ठानां भयात् न उक्तम्। अस्तु, भवन्तः अस्मिन् विषये मां सूचितवन्तः। अस्माकं महाविद्यालये अस्य कृते समितिः अस्ति, उत्पीडनप्रतिरोधसमितिः इति। एषा अध्यापिकासमित्याः सदस्या अस्ति। एषा भवन्तं साहाय्यं करिष्यति। यैः भवन्तं पीडा दत्ता अस्ति तैः कक्षायाम् आमन्त्रयतु। वयं प्रवेशामः वा? आगच्छन्तु सर्वे। भवन्तः सर्वे अत्र अध्ययनार्थं प्रवेशं गृहीतवन्तः वा अपराधः कर्तुं? वदन्तु सर्वे। अन्येषाम् उत्पीडनम् अपराधः भवति इति भवन्तः सर्वे न जानन्ति वा? उत्पीडनकर्ता अपराधस्य कृते 10,000 रूप्यकाणां दण्डः प्राप्तुं शक्यते। वर्षद्वयं कारावासः भवितुं शक्यते। तेन शिक्षणे क्षतिः भविष्यति तथा भविष्ये शासकीयसुविधा अपि कदाचित् प्राप्तुं न शक्यते। ज्ञातं वा सर्वे? तर्हि वदन्तु सर्वे किं करणीयम् इति? शिक्षा दातव्यं वा न दातव्यं? वयं क्षमां कुर्मः। यदि अग्रिमे एतावत् अपराधं न करिष्यामि, एतावत् वचनं दास्यन्ति चेत् क्षमा दातव्यम्। आं महोदयाः, इतः परं पुनः एतादृशी त्रुटिः न भविष्यन्ति। आम्। उत्पीडनं त्यजेत्, सख्यत्वं भवेत्।